नमस्कारः मित्राणि। अद्य वयं भगवद्गीतायाः तृतीयोऽध्यायतः 21 श्लोकं ज्ञास्यामः। यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। श्रेष्ठः पुरुषः यथा यथा आचरति तथा एव लोकस्य अन्याः जनाः अपि आचरन्ति। सः यत् प्रमाणं करोति इत्युक्ते यत् कार्यं कृत्वा एतदेव उदाहरणम् इति दर्शयति अथवा यत् प्रमाणम् इति बोधयति तदेव लोके सर्वे जनाः अनुसरन्ति इत्यर्थः। श्रेष्ठ पुरुष जो आचरण यानी जो काम करते हैं दूसरे मनुष्य भी वैसा ही आचरण वैसा ही काम करते हैं। वह जो प्रमाण या उदाहरण प्रस्तुत करता है समस्त मानव समुदाय उसी का अनुसरण करने लग जाते हैं। नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।